ललिते देवी श्रीमत्सिंहासनेश्वरी भक्तानाम् इष्टदे मातः अभिरामी नमोऽस्तुते। चन्द्रोदयं कृतवती ताटङ्केन महेश्वरी आयुर्देहि जगन्मातः अभिरामी नमोऽस्तुते। सुधाघटेश श्रीकान्ते शरणागतवत्सले आरोग्यं देहि मे नित्यम् अभिरामी नमोऽस्तुते। कल्याणी मङ्गलं देहि जगन्मङ्गलकारिणी ऐश्वर्यं देहि मे नित्यम् अभिरामी नमोऽस्तुते। चन्द्रमण्डलमध्यस्थे महात्रिपुरसुन्दरी श्रीचक्रराजनिलये अभिरामी नमोऽस्तुते। राजीवलोचने पूर्णे पूर्णचन्द्रविधायिनी सौभाग्यं देहि मे नित्यम् अभिरामी नमोऽस्तुते। हारनूपुरकिरीटकुण्डलविभूषितावयवशोभिनीं कारणेशवरमौलिकोटिपरिकल्प्यमानपदपीठिकां कालकालफणिपाशबाणधनुराङ्कुशाम् अरुणमेखलां फालभूतिलकलोचनां मनसि भावयामि परदेवतां। गन्धसारघनसारचारुनवनागवल्लिरसवासिनीं सान्ध्यरागमधुराधराभरणसुन्दराननशुचिस्मितां मन्थरायत विलोचनाम् अमलबालचन्द्रकृतशेखरीं इन्दिरारमणसोदरीं मनसि भावयामि परदेवताम्। स्मेरचारुमुखमण्डलां विमलगण्डलं विमणिमण्डलां हारदामपरिशोभमानकुचभारभीरुतनुमध्यमां वीरगर्भहरनूपुरां विविधकारणेशवरपीठिकां मारवैरिसहचारिणी मनसि भावयामि परदेवताम्। भूरिभारधर कुण्डलेन्द्रमणिबद्ध भूवलयपीठिका वारिराशिमणिमेखला वलयवह्निमण्डलशरीरिणी वारिसारवः कुण्डलां गगनशेखरीं च परमात्मिकां चारुचन्द्ररविलोचना मनसि भावयामि परदेवताम्। शङ्करी शिवशङ्करी शङ्करी शिवशङ्करी कुण्डलत्रिविधकोणमण्डलविहारषड्दलसमुल्लस पुण्डरीकमुखभेदिनी च प्रचण्डभानुतडितोज्ज्वलां मण्डलेन्दुपरिवाहितां ततरङ्गिणीं वरुणरूपिणीं मण्डलान्तमणिदीपिकां मनसि भावयामि परदेवताम्। वारनाननमयूरवाहमुखदाहवारणपयोधरा